जन्माद्यस्य तोऽन्वयादितरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्म हृदाय आदिकवये मुह्यन्त्यं सूरयः तेजोवारिमृदां यथा विनिमयो यत्तत्सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मप्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते कृतिभिः टुट्रोटभित्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः प्रचोदिता येन पुरा सरस्वती वितन्वतास्य अजस्य सतीं स्थितिं हृदि स्वलक्षणा प्रादुरभूत् किल स्यतः समे ऋषीणां वृषभप्रसीदताम् इति वेदव्यासपरत्वेन एकः अर्थः पूर्वं निरूपितः। इदानीं पुनः सरस्वग्रन्थस्य आरम्भे सरस्वती देवी वर्तते, तस्याः चतुर्मुखब्रह्मा वर्तते, तस्याः अभीष्टसाधनं प्रसादः आवश्यकः इति आरम्भे उक्तम्। अतः इदानीं तत्प्रसादश्च अस्माकम् अभीष्टं यद्वर्तते तत् साधयति इत्यभिप्रायेण तेषाम् इदानीं स्तुतिः अत्र क्रियते। तदुच्यते प्रचोदिता येन पुरा सरस्वती वितन्वताजस्य सतीं स्थितिं हृदि स्वलक्षणा प्रादुरभूत् किल स्यतः समे ऋषीणां वृषभप्रसीदताम् इति। पुरा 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 इत्यस्य सृष्टिकाले, सृष्टिकालस्य आदिभागे अजस्य, अजः इत्यस्य आत् जातः अजः, अ इति ब्रह्मा इति वर्तते, अ इत्यस्य विष्णुः इत्यर्थः। एकाक्षरकोशे अकारस्य विष्णुवाचकत्वम् उक्तम्। अतः अकवे अकहवि इत्यादीनां अक्षराणां विष्णुवाचकत्वम् इति उक्तम्। अतः अ इत्यस्य विष्णुः इत्यर्थः। आत् पंचमी विभक्तिः, आत् जातः अजः, विष्णुना प्रादुरभूत् किल चतुर्मुख ब्रह्म, अतः तस्य अजः इति नामधेयम्। अजस्य चतुर्मुखस्य हृदि हृदये सतीं सर्वचेतनेभ्यः उत्तमां स्थितिं, स्थितिं नाम सन्निधानलक्षणां, सन्निधिलक्षणां, सन्निधानम् इत्यर्थः। वितन्वता वितन्वता अर्थात अजस्य हृदि भगवान विष्णुः तन्मनसि पूर्वसृष्टिकाले पूर्वकाले तन्मनसि वेदाः सर्वे वेदाः जाग्रताः आसन्। प्रलयकालानन्तरम् इदानीं पुनः आदिसृष्टिकाले चतुर्मुख ब्रह्मणः मनसि संस्कारेण ते वेदाः सन्त्येव, परन्तु चतुर्मुख ब्रह्मणः स्मृतिपदम् इदानीं न आगच्छन्ति वेदाः। अतः इदानीं किमुच्यते, तन्मनसि योऽयं संस्कारः वर्तते तस्य संस्कारस्य उद्बोधः अनेन क्रियते, भगवता क्रियते। सृष्टिकाले आदिसृष्टिकाले उपदेशो नाम यद्यपि तन्मनसि योऽयं वेदस्य संस्कारः आसीत् तस्य संस्कारस्य उद्बोधकरणं, तस्य संस्कारस्य यदा उद्बोधो भवति तर्हि सर्वं स्मर्यते। अतः संस्कार उद्बोधद्वारेण वितन्वता तदेव उच्यते।
वितन्वत विस्तारयत येन प्रचोदिता भगवता प्रचोदिता येन भगवता विष्णुना कृष्णेन प्रचोदिता प्रेरिता भवति का प्रेरिता अर्थात पूर्व इदानीं प्रलयकालः समाप्तः आदिसृष्टिकालः सम्प्राप्तः तत्पूर्वं पूर्वकल्पः आसीत् तत्कल्पे ब्रह्मणः मनसि सर्वे वेदाः आसन् सर्वदा वेदान् उच्चारयति स्म सः अतः प्रलयकाले किमभूत् तन्मनसि सः वेदः सुप्तः अर्थात् संस्काररूपेण अवशिष्टः इदानीं विष्णुना प्रचोदिता सती भगवता प्रचोदिता का तस्य अजस्य वाणी सरस्वती विष्णुना प्रचोदिता सरस्वती सरस्वती नाम वाक् इत्यर्थः तस्य वाणी का कीदृशी सा वाणी ऋगादि वेदरूपा वाणी तार वाणी तस्य इदानीं तस्य आस्यतः प्रादुरभूत् स्वलक्षण तत्स्वरूपभूता इति वर्तते नित्यत्वरूपाया वेदवाणी संस्काररूपेण अजस्य चतुर्मुखब्रह्मणः हृदि संस्थापिता आसीत् भगवता प्रचोदिता सती इयं वेदवाणी बहिः आस्यतः आगता इयं वेदवाणी प्रादुरभूत् इति उच्यते वेदवाणी तस्य आस्यतः आस्य चतुष्टयात् प्रादुरभूत् अभिव्यक्ता अभूत् अव्यक्तरूपेण आसीत् इदानीम् अभिव्यक्ता अभूत् तदेव उक्तं किल इति तद् अतएव उक्तं चत्वारो निर्गता वेदाः तव वक्तचतुष्टयात् इति प्रमाणं वर्तते अतः तादृश येन प्रचोदिता सती इयं वेदवाणी चतुर्मुखब्रह्मणः आस्यतः प्रादुरभूत् सः ऋषीणां ऋषभः सः विष्णुः ब्रह्मादिज्ञानीनां ऋषीणां ऋषिज्ञाने अतः ऋषिश्च किल दर्शनात् इत्युच्यते अतः ऋषीणां नाम ब्रह्मज्ञानिनां ब्रह्मादिज्ञानिनां ऋषभः ज्ञानप्रदः श्रेष्ठः परम वागीश्वरी पतिः कः नारायणः मे प्रसीदताम् इदानीं मद्विषये प्रसन्नो भवतु इति आशा क्रियते इदानीम् अयञ्च एकः अर्थः पूर्वस्मिन् दिने मया उक्तः अन्यः अर्थः व्यासम् उद्दिश्य उक्तः सः अर्थः इदानीम् अपरः अर्थः उच्यते अथवा इति पुरा पुनः पुरा नाम शास्त्रप्रबन्धे शास्त्रप्रबन्धे अधिकृतेन अजस्य चतुर्मुखस्य इति नार्थः इदानीं मम पितामहस्य शुकाचार्यः वदति इदानीं तत्परत्वेन इदानीम् अर्थः पुरा शास्त्रप्रबन्धे अधिकृतेन मम अजस्य मम पितामहस्य पराशरस्य तस्य पिता वेदव्यासः तस्य पिता पराशरः अतः अजस्य इत्यस्य अर्थः कः मम पितामहस्य इत्यर्थः यतः अजशब्दः अजः पितामहेनादौ इति कोशः वर्तते
अजशब्दस्य पितामहः इत्यर्थः वर्तते, अनादिः इत्यपि अर्थः वर्तते। अतः अत्र अजस्य मम पितामहस्य पराशरस्य हृदि स्थितां ज्ञानोपदेशलक्षणां स्थितिं वितन्वता तत् हृदि स्थितिं वितन्वता, स्थितिं नाम ज्ञानोपदेशलक्षणां स्थितिं वितन्वता येन व्यासेन वेदव्यासेन प्रचोदिता। प्रचोदिता नाम उद्भाविता, असंक्लिप्ता, स्वलक्षणा, स्वयोग्य सर्गादि लक्षणा सरस्वती। सरस्वती नाम इदानीं किं? व्यासेन प्रचोदिता स्वलक्षणा स्वयोग्य सृष्टिरूपा सरस्वती अर्थात् भागवत संहिता रूपा यस्य आस्यतः प्रादुरभूत्, यस्य वेदव्यासस्य आस्यतः मुखतः प्रादुरभूत् स ऋषीणां ऋषभः, ऋषीणां ऋषभः श्रेष्ठः व्यासः, महर्षीणामहं व्यासः इति कृष्णः उक्तवान्। अतः सः ऋषीणां ऋषभः व्यासः मे प्रसीदतु इति अपरः अत्र अर्थः वर्तते। अनन्तरं प्रचोदिता येन पुरा सरस्वती वितन्वता अजस्य सतीं स्थितिं हृदि स्वलक्षणा प्रादुरभूत् किल स्यतः समे ऋषीणां ऋषभः प्रसीदतां भूतैर्महद्भिः य इमाः पुरो विभुः निर्मायशेते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् भगवान् वचांसि मे इति वर्तते। इदानीं देहेन्द्रियादिप्रवर्तकं हरिं प्रसादयितुम् इच्छति। इदानीं देहेन्द्रियाणां प्रवर्तकः कः? हरिः। अतः हरेः प्रसादः आवश्यकः इति दृष्ट्या हरिप्रसादम् इच्छति। भूतैर्महद्भिः य इमः पुरो विभुर्निर्माय शेते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडशात्मकः सः अलङ्कृशिष्ट भगवान् वचांसि मे इति अत्र अयमर्थः। यो विष्णुः यः इति वर्तते तत्र, यः विष्णुः महद्भिः व्याप्तैः भूतैः पृथिव्यादि पञ्चभूतैः पुरः अस्माकं यानि शरीराणि विलसन्ति तानि शरीराणि कस्मात् निर्मितानि? पञ्चभूतेभ्यः। अतः व्याप्तैः सर्वत्र व्याप्तैः भूतैः पृथिव्यादिभिः पञ्चभूतैः पुरः पुरौ पुरः इति वर्तते। पुरः नाम शरीराणि निर्माय विष्णुः निर्माय अमूषु पूर्षु आत्मादिरूपैः अमूषु पूर्षु आत्मादिरूपैः शेते सः अस्माकं शरीरं निर्माय अस्माकं शरीरे भगवान् शेते इति उच्यते। भगवान् अस्माकं शरीरे शेते। किञ्चिदिव अवशिष्टं किं करेण्ट् अत्र चार्ज् बहु कम् अभूत्, प्रायः गच्छति इति मन्ये। अमूर्षु शेते यत् यस्मात् तत एव यः पुरुषः अत एव तस्य
पुरुषः इति विष्णोः नामधेयम् कुतः पुरुषयनयोगेन पुरुषनाम पुरुषेते इति पुरुषः तस्य पुरुषः इति अत एव नामधेयम् तस्य इदमे वशिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः इति उक्तम् अतः तस्य इदमे वशिरः इत्यादि श्रुतेः इदं शरीरमेव तस्य आवासस्थानं भवति शरीरं भवति कस्य विष्णोः एवञ्च एतस्मिन् शरीरे शेते इति दृष्ट्या तस्य पुरुष इति नामधेयं संगच्छते गोलकात्मदेहव्याप्तत्वाद्वा षोडशात्मकः अनन्तरं सः षोडशात्मकः वर्तते षोडशात्मकः इति कुतः इति चेत् अस्मिन् देहेपि सर्वत्र सर्वाणि यानि इन्द्रियाणि अस्मिन् देहे विलसन्ति सर्वत्रापि यद्यपि अस्माकं देहे षोडश तत्त्वानि सन्ति तेषु तत्त्वेष्वपि भगवान् वर्तते अतः सः षोडशात्मकः इति उच्यते तदेव उच्यते षोडशात्मकः सः षोडशात्मकत्वं कथम् इति चेत् एकादश इन्द्रियाणि सन्ति पञ्चभूतानि सन्ति अतः एकादश षोडशत्वम् आगतम् एकादश इंद्रिय पंचभूत व्यापी षोडश गुणान् शब्दादि विषय सारान् सह भुङ्क्ते सह षोडशात्मकः षोडश गुणान् भुङ्क्ते अर्थात् शब्दादि विषय सार पदार्थं सारान् सह भुङ्क्ते न दुःखानि भगवतः दुःखस्य भोगो कदापि नास्ति सह भगवान् स्वविषय पुराणं व्याकर्तुकामस्य मे सह भगवान् विष्णुः वेदव्यासः स्वविषय पुराणं यद्वर्तते श्रीमद्भागवतं तस्य व्याख्यानं कर्तुम् अहं प्रवृत्तः एवञ्च व्याकर्तुकामस्य मे वचांसि अलङ्कृषीष्ट मद्वचनानि सह अलङ्कृषीष्ट स्वप्रीतिजनकानि कुर्यात् अलङ्कृषीष्ट इति वर्तते अलङ्कृषीष्ट अलङ्कृषीष्टाताम् अलङ्कृषीषत इति स्वप्रीतिजनकानि कुर्यात् इति विधिलिङ्गे एतत् सर्वेषां प्रीतिजनकानि कुर्यात् इति अत्र अन्वयः भूतैर्महद्भिः यैमः पुरो विभुः निर्मायशेते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृषीष्ट भगवान् वचांसि मे किमपि तत्र किमपि लोपः भवति भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृषीष्ट भगवान् वचांसि मे सोऽलङ्कृषीष्ट भगवान् वचांसि मे इति वर्तते अर्थात् अत्र इदानीं शुकाचार्यः प्रार्थनां करोति मद्वचसि सः भगवान् आगच्छतु मद्वचश्रवणेन सर्वेषां यथा प्रीतिः भवेत् तादृश प्रीतिजनकत्वं मद्वचने भवान् स्थापय इति वेदव्यासं स्वपितरं सः प्रार्थयति अन्यथा कदाचित् अस्माभिः वाक्यं युज्यते अस्माभिः वाक्यं वयम् उच्चारयामः परन्तु समेषां जनानां प्रीतिरेव न भवति कुतः भगवत्प्रसादो नास्ति अतः प्रीतिजनकत्वं तस्मिन् वाक्ये न भवति अतः प्रीतिजनकत्वं यदि आवश्यकं चेत् भगवतः स्मरणपूर्वकं वाक्यानां प्रयोगः स्यात् तर्हि अस्मद्वाक्येन अन्येषां भक्तानां प्रीतिः मनसि उदेति अतः
वाक्यस्य प्रीतिजनकत्वमपि भगवदधीनं भवति। अतः इदानीं प्रार्थयते वेदव्यासं शुकाचार्यः, अहं तु भागवतं वदामि सर्वं, परन्तु तेन श्रुतेन तेन भागवतेन सर्वेषां प्रीतिः यथा भवेत् तथा भवानेव करोतु, तव अनुग्रहादेव मद्वाक्येन अन्येषां प्रीतिर्भवति इति स्पष्टमुच्यते तेन। अत्यन्तं विनीतः शुकाचार्यः स्वपितरमुद्दिश्य भगवन्तम् उद्दिश्य भूतैर्महद्भिः येयुमः पुरो विभुः निर्मायचेते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडशात्मकः सोऽलङ्कृचेट्ट भगवान् वचांसि से। हरे नमः। मम किञ्चिदिव काफ् भवति, अत्यधिकं भवति। हरे नमः। सम्यक् धन्यवादः। भवेत्। धन्यवादः।